श्रीगणेशकवचं श्रीगणेशाय नमः। गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा। दैत्या नानाविधा दुष्टाः साधु देवद्रुहः खलाः। अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रियुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसङ्घे ऊरु मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्तत्स्थानं धूम्रकेतुः सदावतु। अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः। कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः। दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत्। राक्षसासुरवेताल ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्द्रुतं। मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं। तत्तत्फलमवाप्नोति साधको नात्र संशयः।
एकविंशतिवारञ्च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यञ्च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव। गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्तस्थानं धूम्रकेतुः सदावतु अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा
कपिलो जादिकं पातु गजास्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारञ्च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यञ्च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्तस्थानं धूम्रकेतुः सदावतु अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो
नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजास्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्द्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे
ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्तत्स्थानं धूम्रकेतुः सदावतु अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिः स आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलोजादिकं पातु गजास्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्द्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ
जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्तस्थानं धूम्रकेतुः सदावतु अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजास्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्द्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि मुनिरुवाच
ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्तस्थानं धूम्रकेतुः सदावतु अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजास्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्द्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये
मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव। गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्तस्थानं धूम्रकेतुः सदावतु अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजास्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु
विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारञ्च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यञ्च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्तस्थानं धूम्रकेतुः सदावतु अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः
ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजास्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्तस्थानं धूम्रकेतुः सदावतु
अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिः आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजास्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्द्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु
हेरम्बोजठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्तस्थानं धूम्रकेतुः सदावतु अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिः स आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलोजादिकं पातु गजास्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्द्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव गौरी उवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुरमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः
अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो निरासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्तस्थानं धूम्रकेतुः सदावतु अमोदस्त्वाग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजास्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भव। श्रीगणेशपुराणे उत्तरखण्डे 85तमोऽध्याये गणेशकवचं सम्पूर्णम्। प्रिय दर्शकों,
बुधवार के दिन भगवान गणेश जी का यह स्तोत्र श्रवण करने से सभी प्रकार के संकट दूर होते हैं, व्यापार वृद्धि, घर में सुख शांति आदि की प्राप्ति होती है। आप पाठ अवश्य श्रवण करें और हमारे चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।